ध्रुवन्ते राजा वरुणो ध्रुवं देवो बृहस्पतिः ध्रुवन्द्र इन्द्रस्साग्निश्च राष्ट्रं धारयतां ध्रुवं पर्वतैवाभिजाजलिः इन्द्रैवेह ध्रुवस्तिष्ठा इह राष्ट्रमुदारज अभितिष्ठव्रतन्यतः धरे सन्तु शद्रवः इन्द्रैव वृद्रः दुष्टा देवीं वासवजनयन्त देवाः तां विश्वरूपा प्रसवो वदन्ति सा नो मन्द्रेणमूर्जन्द्वहाना धेनुर्वागस्मान्वसुष्ठुतयितु सुमुहूर्तोऽस्तु सुप्रतिष्ठितमस्तु हृद्यास्महं जेरणवसोपस्यामित्रं देवं मित्रतेजन्नोस्तनूरातान् हविषा वृतयन्तः सदञ्जीवशरदस्य वीराः सर्वेषां देवी प्रसादेन दीर्घायुष्यमस्तु। Namaskaram. Welcome to Sahasrara Divine Rituals. Today we are going to perform the Vasanta Navaratri 2026 special Day 5 Saubhagya Lalita Trisati Puja. We are going to start with Sri Vidya Vallabha Mahaganapati Puja, then Puja Sankalpa, then Lalita Maha Tripura Sundari Havagana and Sodashopachara Puja, and Day 5 Saubhagya Lalita Trisati Puja, and finally with Prasada. Now our Gurukul begins with Ganapati Puja. Om Shri Mahaganapataye Namaha. शुक्लां भरतरं विष्णुं श्रीवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये ओं। ओम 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 भूर्भुवस्सुरं मम भातद्वस्ते दुर्दक्षयद्भाराशि परमेश्वरप्रीत्यर्थं तदेव लग्नं सुदिनं तदेव ताराबलं चन्द्रबलं तदेव विद्याबलं देवबलं तदेव लक्ष्मीपते ते वाणीपते ते गौरीपते शङ्करजिगुं स्मरामि। करिष्यमाणस्य कर्मणः आरम्भात् पूर्तिकालपर्यन्तं निर्विघ्नेन परिसमाप्त्यर्थमादौ विघ्नेश्वरपूजां करिष्ये। आदौ विघ्नेश्वरपूजां करिष्ये। अक्षतान्यस्य अवउपस्पृश्य ॐ अर्घजलेन गणपतिं प्रोक्ष्य ॐ गणानाहं त्वा गणपतिं हवामहे कविं कवीनां भामश्रवस्तं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पदान शृण्वन्नोदभिश्रीभसाधरं गजारणं चन्द्रशवानवर्णं स्वदन्तपाशां कुशलढुकानि हस्तैर्तधारं कमलासनस्थं विघ्नेश्वरं नौमि सदा प्रसन्नौ। ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरुण सर्वजनं मे समानय स्वाहा। भूर्भुवस्सुरमस्मिन् बिम्बे श्रीविद्यावल्लभमहागणपतिं ध्यायामि। श्रीविद्यावल्लभमहागणपतिम् आवाहयामि। श्रीविद्यावल्लभमहागणपतये नमः। आसनार्थमक्षतां समर्पयामि। श्रीविद्यावल्लभमहागणपतये नमः। पादयोपाद्यं समर्पयामि। श्रीविद्यावल्लभमहागणपतये नमः। हस्तयोर्घ्यं समर्पयामि। श्रीविद्यावल्लभमहागणपतये नमः। आचमनीयं समर्पयामि। श्रीविद्यावल्लभमहागणपतये नमः। उदबद्धं समर्पयामि। श्रीविद्यावल्लभमहागणपतये नमः। शुद्धोदकस्नानं समर्पयामि। स्नानानन्तरमाचमनीयं समर्पयामि। श्रीविद्यावल्लभमहागणपतये नमः। वस्त्रयज्ञोपद उत्तरीय आभरणार्थे अक्षतां समर्पयामि। श्रीविद्यावल्लभमहागणपतये नमः। दिव्यपरिमळगन्धान्धारयामि। गन्धस्य प्रलङ्करणार्थं हरिद्राकुङ्कुमं समर्पयामि। मङ्गलाक्षतां समर्पयामि। पुष्पमालां समर्पयामि। पुष्पैः सम्पूजयामि। ॐ सुमुखाय नमः। ॐ एकदन्ताय नमः। ॐ कपिलाय नमः। ॐ गजकर्णकाय नमः। ॐ लम्बोदराय नमः। ॐ विकटाय नमः। ॐ विघ्नराजाय नमः। ॐ विनायकाय नमः। ॐ धूमकेतवे नमः। ॐ गणाध्यक्षाय नमः। ॐ बालचन्द्राय नमः। ॐ गजारणाय नमः। ॐ वक्रतुण्डाय नमः। ॐ शूर्पकर्णाय नमः। हेरम्बाय नमः। ॐ स्कन्धपूर्वजाय नमः। श्रीविद्यावल्लभमहागणपतये नमः। नानाविधपरिमळपत्रपुष्पाणि समर्पयामि। ॐ दशद्रव्यसमायुक्तं सुगन्धं सर्वदेवानां रूपोऽयं प्रतिदृश्यतां। श्रीविद्यावल्लभमहागणपतये नमः। धूमाघ्रापयामि। धूपानन्तरमाचमनीयं समर्पयामि। साज्यं त्रिवत्सिसंयुक्तं वन्दिना ज्योतिषं मया ग्रहाणमङ्गलं दीपं त्रैलोक्यतिमिरापहं। श्रीविद्यावल्लभमहागणपतये नमः। ज्ञानप्रदोषिदीपं दर्शयामि। अनन्तरमाचमनीयं समर्पयामि। भूर्भुवस्सुवः फलेन फलितं सर्वं त्रैलोक्यं चराचरं वरस्यास्य प्रदानेन स्वराष्ट्रमनोहरदाः। श्रीविद्यावल्लभमहागणपतये नमः। प्रथमात्मने नमः। द्वितीयात्मने नमः। तृतीयात्मने। कर्पूरनीराजनं सन्दर्शयामि। अनन्तरम् आचमनीयं समर्पयामि। दिव्यरक्षां धारयामि। ॐ हर। Please take the Vallabha Ganapati Puja Karpura Arati. योपां पुष्पं वेधा पुष्पवान् प्रजावाहन् कुसुमान् भवति। चन्द्रमावापां पुष्पं पुष्पवान् प्रजावाहन् कुसुमान् भवति। एवं वेदा योपामायतनं वेधा आयतनवान् भवति। श्रीविद्यावल्लभमहागणपतये नमः। विधोक्तं पुष्पाञ्जलिं समर्पयामि। गणपतिं प्रार्थ्य। ॐ वक्रतुण्डमहाकाय सूर्यकोटिसमप्रभा विघ्नं कुरु मे देवा सर्वकार्येषु सर्वदा। सुमुखश्चेकदन्तस्य कपिलो गजकर्णकः लम्बोदरस्य विकटो विघ्नराजो विनायकः धूमकेतुर्गणाध्यक्षो बालचन्द्रगजाननः वक्रतुण्डः शूर्पकर्णो हेरम्बस्कन्दपूर्वजः कलासङ्ख्यानि नामानि यत्पडे शृणुजातपि विद्यारम्भे विभागेषु प्रवेशे निगमे तथा शङ्कराणि सर्वकार्येषु विघ्नस्तस्य न जायते। मन्त्रहीनं क्रियाहीनं भक्तिहीनं गणाधिपा यत्पूजितं मया देव परिपूर्णं ततस्तु ते। अभीप्सितार्थसिद्ध्यर्थं पूजितो यत्सुरैरपि सर्वविघ्नस्थिते तस्मै श्रीगणाधिपतये नमः। गणपति என்றிடக் கலங்கிடும் பல்வினை கணபதி என்றிடக் காலமும் கைதொழும் கணபதி என்றிடக் கர்மம் ஆதலால் கணபதி என்றிடக் கவலைகள் தீருமே। श्रीविद्यावल्लभ महागणपतये नमो नमः। अनन्तकोटि मनसाभीष्ट प्रार्थना प्रदक्षिण नमस्कार पुष्पाञ्जलिं समर्पयामि। छत्रचामरा समस्तोपचारार्थे अक्षतां समर्पयामि। गणजा पूजया श्रीविद्यावल्लभ महागणपतिः प्रीयतां। पुनरक्षदानाधाय कुट्टणं कृत्वा शुक्लां वरदं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत्। सर्वविघ्नोपशान्तये ॐ भूः। ॐ ॐ ॐ भूर्भुवस्सुरम् अमोघात्तसमस्ते दुर्दक्षयद्वाराशि परमेश्वरप्रीत्यर्थं शुभाभ्यां शुभे शोभने मुहूर्ते अद्य ब्रह्मणः द्वितीयपरार्धे श्वेतपराहकल्पे वैवस्वतमन्वन्तरे अष्टाविंशतिमेकलियुगे प्रथमे पादे जम्बूद्वीपे भारतवर्षे भरतखण्डे मेरोः दक्षिणे पार्श्वे शकाब्धेऽस्मिन् वर्तमाने व्यवहारिकप्रसंवत्सराणां मध्ये स्वस्ति श्रीमङ्गलकरविश्वासनाम संवत्सरे उत्तराजने श्रीशरतो मीनमासे शुक्लपक्षे मङ्गलपञ्चम्यां सुपतितो वासरः वासरस्तद्य सोमवासरयुक्तायां कृत्तिका नक्षत्रयुक्तायां शुभयोगशुभकरण एवं गुणसद्गुणसकलविशेषणसुष्टायाम् अस्यां वर्तमानायां पञ्चम्यां शुभदितौ ममोभातसमस्ते दुर्दक्षयद्वाराशि परमेश्वरप्रीत्यर्थं विशेषतः। Now we are going to perform a Puja Sankalpa for our registered devotees. Aishwarya and family. Jambu Magarishi Gotram, Mula Nakshatram, Dhanur Rasi, Aishwarya. अस्य यजमानस्य सह कुटुम्बस्य। Karthik and family. Keda Nakshatram, Vrishika Rasi, Karthik. अस्य यजमानस्य सह कुटुम्बस्य। अवर्णी नक्षत्रे वेङ्कटरासु जातं लोकेश नामधेयं, सदभरण नक्षत्रे कुम्भरासु जातं सुजन नामधेयं, जन्मनक्षत्रे जन्मरासु जातं नामनक्षत्रे नामरासु जातं सहस्रारा डिवेन्सु साम्नालङ्कृतम्। अस्य यज्ञसा राजां सर्वेषां यजमानकर्तॄणाम् आचार्यकर्तॄणां सर्वेषां च क्षेमस्थैर्यधैर्यशौर्यवीर्यपथिक अभयभाग्य आजुः आरोग्य आनन्द ऐश्वर्याणाम् अभिवृद्ध्यर्थं रोगदृढगात्रदासिद्ध्यर्थम् अस्मिन् आलयस्य विराजमानसिद्धलक्ष्मीवल्लभासमेत महागणपते श्रीविद्या वाञ्छाकल्पलता महागणपति वल्ली देवसेना समेत शिवसुब्रह्मण्यशक्तिवेलायुधस्वामी श्री सौभाग्यबालात्रिपुरञ्जम्बिका सौभाग्य महावाराख्यम्बिका क्षेत्रबाल वडगनाथ भैरव आदित्यादि नवग्रह देवता रन्तिकेश्वर इत्यादि परिवार देवता सहितस्य साम्ब परमेश्वर सहचर श्री विद्या ललिता महात्रिपुरसुन्दरी पराभट्टारिका परिपूर्ण कृपाकटाक्षसिद्ध्यर्थं विशेषताभ्यर्थिन आराधित श्री सौभाग्य ललिता परमेश्वरी परिपूर्ण कृपाकटाक्षसिद्ध्यर्थं कृपाकटाक्ष प्रसादेन सर्वेषां इतः पूर्वं कृतानां इदानीं यजमानानां इतः परं करिष्यमाणानां समस्तकार्येषु निर्विघ्नता सिद्ध्यर्थं समस्त कार्येषु मध्ये सम्भावित विघ्नचेतनपूर्वकं तामसदोषनिवृत्तिपूर्वकं कार्येषु सर्वत्र सर्वदा सर्वदानुकूलफलप्रसादसिद्ध्यर्थं समस्त मङ्गलवाप्तिसिद्ध्यर्थं सर्वेषाम् अन्तर्दृष्टि बहिर्दृष्टि हितदृष्टि अहितदृष्टि नेत्रदृष्टि प्रतिकूलदृष्टि अनुकूलदृष्टि इत्यादि सकलविधदृष्टिबाधादृष्टि उपद्रवाणां यदक्षणेन निवारणफलसिद्ध्यर्थम् अन्तश्शत्रु बहिश्शत्रु हितशत्रु अहितशत्रुवादि सकलशत्रुबाधा निवारणार्थं समस्तरूपेण चतुर्प्रयुक्त मन्त्रस्याकर्षणं वारस्तम्भनं वारणोच्चारणं मन्त्रवेदन इत्यादि अष्टकर्मप्रयोगादि शत्रुपद्रवाणां यदक्षणेन निवारणफलसिद्ध्यर्थं समस्तरूपेण मङ्गलवाप्तिसिद्ध्यर्थं सर्वेषां भक्तमहाजनानां पादादिशिरःपर्यन्तं शिरसादिपादपर्यन्तं मध्ये सम्भावित। सकलव्याधिबाधा निवृत्तिपूर्वकं अरोगदगात्र दीर्घ आयुष्यप्राप्तिसिद्ध्यर्थं सुगन्धलीनां दीर्घसुमङ्गल्यवाप्त्यर्थं सर्वेणां विद्यार्थीनां धर्ममार्गेण सकलविद्या पठन पाठन करण मरण लेखन पूर्णाभ्यास अभिवृद्धिप्राप्तिसिद्ध्यर्थं गङ्गाप्रवाहिर वाक्साधुर्यप्राप्त्यर्थं अक्षरलक्षण गीतमूलपरीक्षायां प्रथमश्रेण्य उन्नतोन्नतस्थानविधिप्रवाप्तिसिद्ध्यर्थं सर्वेषां भक्तमहाजनानां सकलक्षेमाभिवृद्ध्यर्थं सर्वेषां युवयुवतीनां शितकालसत्कलत्र विवाहपरम्पराभक्तिप्राप्त्यर्थं सर्वेषां दम्पतीनाम् अन्योन्यैक्यमन्दिस्नेहभावप्रेमसमृद्धिसिद्ध्यर्थं सर्वेषां पुत्रार्थीनां च उचितकालसुगुणानेकसत्सन्तानजीवित्सपुत्रजीवित्सपुत्र्यवाप्तिसिद्ध्यर्थं तत्विषये सम्भावितविघ्नतामसदोषाणां निवारणफलसिद्ध्यर्थम् आदित्यानुग्रहदेवताः सर्वेषां भक्तमनः जनानां च जन्मलग्नरीत्या चन्द्रलग्नरीत्या द्विद्वादश सप्ताष्टमस्थानेषु सद्ग्रहाणां नैरीक्षग्रहाणां पापग्रहसंयोगादिसमस्तग्रहदोषाणां योगक्षणे निवारणफलसिद्ध्यर्थं समस्तग्रहाणां शुभ एकादशस्थानस्थितिफल अवाप्तिसिद्ध्यर्थं समस्तरूपेण मङ्गलावाप्तिसिद्ध्यर्थं सर्वेषां दुःस्वप्न दुःसहुड दुर्गति दौर्मनस्य दुर्भिक्ष दुर्व्यसन दुस्सह दुर्यसांसि उत्पाद ताप विषभीतिमशत्रकार्तिं यातीं च नाशकतुमे जगतां दुःखोपद्रवाणां निवृत्तिद्वारा समस्तमङ्गलावाप्तिसिद्ध्यर्थं सर्वेषां भक्तमहाजनानाम् अप्राप्तलक्ष्मीनिवारणार्थं प्राप्तलक्ष्मीधर्मार्गेण सरकारसंरक्षणप्राप्तिसिद्ध्यर्थं सर्वेषां भक्तमहाजनानां कर्पगणिति गच्छगणिति शङ्करणिति पद्मनिधि नन्दनिधि निरणिति मुकुन्दनिधि वरणिधि महापुष्पनिधि देवनिधि चिन्तावणिधि पारिजातनिधि मन्दारनिधि चन्दारणिधि हरिचन्द्रनिधि अमृतनिधि इत्यादि षोडशनिधि प्राप्तिपूर्वकं धनकनकवस्त्रवाहन देवहिरण्यभुवनभोग्यकण्ठ साम्राज्यविच्छिदन्तति शत्रुपराजय शतपीठलक्ष्मीकटाक्षप्राप्त्यर्थं सर्वेषां भक्तमहाजनानां नूतनग्रहप्राप्तिसिद्ध्यर्थं जीवितगृहेषु वास्तुसङ्ख्यशून्यादि अन्तरिक्षविघ्नदोषाणां निवारणार्थं समस्तरूपेण प्रतिबन्धकदोषबाधादीनां निवारणफलसिद्ध्यर्थं सुभिक्षभूमि सुभिक्षे गृहलाभप्राप्तिसिद्ध्यर्थं सर्वेषां भक्तमहाजनानां मनस्सङ्कल्पितसमस्तप्रार्थनाः पूर्णफलितप्राप्तिसिद्ध्यर्थं सर्वेषां भक्तमहाजनानां मनस्सञ्चल मनक्लेश मनस्शोक मनस्सङ्कट मनश्चिन्ता निवारणार्थं क्षणे क्षणे मनसा सन्तोषकरप्राप्त्यर्थं श्रीदेवी परिपूर्णसान्निध्यकरवरप्रसादसिद्धिद्वारा भविष्यत्काले सदा सन्तोषकर सकलसौभाग्यकर सकलसम्पत्कर सकलश्रेयस्करप्राप्तिसिद्धिद्वारा ललितानवरात्रिपुण्यकालपञ्चमदे श्रीललिता महात्रिपुरसुन्दरी यथाशक्ति ध्यान आवाहनादि षोडशोपचार पूजा पुरस्सर श्री सौभाग्य ललिता महामन्त्रसहित ललिता त्रिशति नामार्चन पूजां करिष्ये करिष्यामः। परमेश्वरं प्रीणयामि। अक्षतानुत्तरतो निरस्य अभवुपस्पृश्य ॐ गणानाहं त्वा गणपतिं भवामहे कविं कवीनां भवंश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पदानशृण्वन्नोदविश्रीरसाधनं महागणपतये समस्तोपचारान् समर्पयामि। अस्मात् बिम्बात् महागणपतिं यदासुगमदास्तां दृष्टा भजामि। स्वभणार्थे क्षेमाय पुनरागमनाय च। ॐ क्षत्रस्य राजा वरुणोति राजः नक्षत्राणां शतभिषक् तौ देवेभ्यः दीर्घमायुः वल्लभमहागणपतिप्रसादफलसिद्धिरस्तु। Please take the Mahaganapati Prasada. अतः प्रधानपूजा प्रारम्भः। ॐ बं भद्रकाली नमः, बं भैरवाय नमः, लं लम्बोदराय नमः। हस्ते जलमाधाय पृथिव्यामेरुपुरुषैः कूर्मो देवतासने विनियोगः। पृथिवी त्वया दता लोका देवी त्वं स्नादता त्वं सदारेवां देवी पवित्रं गुरुशासनम् अनन्तासनाय नमः, वीरासनाय नमः, सनासनाय नमः, योगासनाय नमः, आधारशक्तिकमलासनाय नमः। सुखासने उपविश्य ॐ रक्तद्वासशक्तियुक्तादिद्वीपनाथाय नमः। भूमौ पुष्पाञ्जलिविधेयजा। ॐ समस्तप्रकटगुप्तगुप्तधरसम्प्रदायकुलोद्धिरण्यगर्भरहस्य दीर्घस्य परापरादिरहस्य योगिनीचक्रदेवतां भ्यो नमः। मूर्तिनिबद्धाञ्जलिः श्रीगुरो दक्षिणामूर्ते भक्तानुग्रहकारके अनुज्ञां देहि भावन् ललिताय च नाजमे। अधिक्रोरमहाकाय कल्पान्तधर्म भवे वैरवादि नमस्तुभ्यमनुज्ञां दातुमर्हसि इत्यनुज्ञां श्रावयेत्। ॐ अदतीर्थपात्रे ॐ अग्निं भूतं वृणीमहे होतारं विश्ववेदसमस्य यज्ञस्य विप्रदं रां ह्रीं ह्रूं ह्रैं ह्रौं रः रमलवरजुं। ॐ अग्निमण्डलादि नमः। ॐ धूम्राक्षसकरादिभ्यो नमः। पात्रे आसत्येन सार्धवानोर्वेशकनमृतमृत्युञ्जाहिरण्येन सुवितारतेनादे भोजादिभुवना विवस्यन्। हां ह्रीं हूं ह्रैं हौं हः मणवरजुमादित्यमण्डलादि नमः। कविन्यासासकरादिभ्यो नमः। आभ्यायस्वसमेतदेवस्वदस्सोमवृष्णिजं भवावाचस्य सङ्काते। ॐ सां सीं सूं सैं सौं सः समरवरजुं सोमण्डलाय नमः। अमृतादिषोडशकलादिभ्यो नमः। तन्मध्ये कलशस्य मुखे विष्णुकण्ठे रुद्रसमाश्रितः मूले तत्रस्थो ब्रह्मा मातृगणास्तुताः विश्वजातरा सर्वे सम्पद्दीवासुन्दरा ऋग्वेदो सामवेदोऽप्यधर्मणः अन्ते सर्वे कलशां समाश्रिताः आयान्तु देवी पूजार्थं दुर्भिक्षेकारकाः गङ्गे यमुने शैवा गोदावरी सरस्वती नर्मदा सिन्धु कावेरी जलेऽस्मिन् सन्निधिं कुरु। स्वधा देव्यै युक्तहे सर्वसिद्धिश्रीकर्णस्तुतिप्रचोदयात्। स्वधा देव्यै युक्तहे सर्वसिद्धिश्रीकर्णस्तुतिप्रचोदयात्। स्वधा देव्यै युक्तहे सर्वसिद्धिश्रीकर्णस्तुतिप्रचोदयात्। स्वधा देव्यै युक्तहे सर्वसिद्धिः च धीमहि तन्नस्तुतिप्रचोदयात्। भगवजां तज्जलैः देवी बिम्बं प्रोक्ष्य पूजामण्डपं च प्रोक्ष्य देवताबिम्बं च प्रोक्ष्य स्वात्मानं प्रोक्ष्य पूजाद्रव्यां च प्रोक्ष्य सर्वं शुचिः। हे गण्डे सुस्वरे पीठे गण्डात्मनिपूर्ते वादयन्तु घण्टादेवं प्रपूजयेत्। ॐ सर्ववाद्योत्तमे गण्डे देवानां वल्लभे शुभे देवी पूजनकालोऽयं त्वां तु सम्पूजयाम्यहम्। ॐ आगमार्थं देवानां गमनार्थं च राक्षसां तत्र देवता कोनलाञ्चलम् इति घण्टां सन्दाट्याम्। ॐ दीपदेवी महादेवी शुभं भवतु मे सदा यावत् पूजा समाप्तिः स्यात् तावत् प्रज्वलन् स्थिरा दीपदेव्यै नमः। सर्वस्वरूपे सर्वेशे सर्वशक्तिसमन्विते ऐश्वर्यमाधुरारोग्यं मङ्गलं देहि मे शुभे। दीपमहालक्ष्मी नमः। प्रार्थनापूर्वं नमस्कारान् समर्पयामि। ॐ देहो देवालयप्रोक्तो जीवो देवसनातनः तेजज्ञानमाल्यं सोऽहं भावेन पूजयेत्। ॐ आत्मा मे शुद्ध्यन्तां ज्योतिरहं विरजामिवात्मा पूजा शुद्धिः स्वाहा। अन्तरात्मा मे शुद्ध्यन्तां ज्योतिरहं विरजामिवात्मा पूजा शुद्धिः स्वाहा। परमात्मा मे शुद्ध्यन्तां ज्योतिरहं विरजामिवात्मा पूजा शुद्धिः स्वाहा। अन्नमय प्राणमय मनोमय विज्ञानमय आनन्दमयमात्मा मे शुद्ध्यन्तां ज्योतिरहं विरजामिवात्मा पूजा शुद्धिः स्वाहा। आमात्मने नमः, मन्तरात्मने नमः, परमात्मने नमः, ज्ञानात्मने नमः, आत्मदेवताभ्यो नमः। समस्तोपचारान् समर्पयामि। ॐ आब्रह्मलोकादाशेषादालोकालोकमृता देवसन्धि देवास्तेभ्यो नित्यं नमाम्यहम्। ॐ नमो ब्रह्मादिभ्यो ब्रह्मविद्यासम्प्रदायकर्तृभ्यो वंशऋषिभ्यो महद्भ्यो नमो गुरुभ्यः। सर्वोपकृतरहितप्रज्ञानगणः प्रत्यगर्तो ब्रह्माहमस्मि सोऽहमस्मि ब्रह्मैवाहमस्मि। नित्यानन्दं परमसुखदं हेवनं ज्ञानमूर्तिं विश्वाधीनं गदरसरसं तत्त्वमस्यादिलक्ष्यम् एकं नित्यं विपरमचरं सर्वदी साक्षिभूतं भावाधीनं त्रिगुणरहितं सद्गुरुं तं नमामि। शिवाचार्यपर्यन्तां शङ्कराचार्यमध्यमामस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्परां श्रीगुरुवरगुरुपरमेष्टिगुरुचरणारविन्दाभ्यां नमः। ॐ सामान्यार्घ्यजलेन देवीपीठं प्रोक्ष्यां पीठपूजामारभेत्। ॐ ॐ रक्तशुक्लात्मक श्रीगुरुचक्रेश्वराय नमः। अष्टोत्तरशतास्थितरुणसन्निभमहागणेशाय नमः। ॐ चक्षुष्मध्या चाजा देव्या युक्तसहस्रकिरणाय नमः। अमृतां बोधितो त्रिपुरा गायत्रीं वा देव्यै नमः। रत्नद्वीपे दीपनाथाय नमः। नानावृक्षमहोद्याने कारनाथाय नमः। कल्पवृक्षवाटिकायां सुन्दरनाथाय नमः। ॐ सन्तानवाटिकायां गिरीश्वरनाथाय नमः। हरिचन्द्रवाटिकायां वर्षरथनाथाय नमः। मन्दारवाटिकायां शरदृतनाथाय नमः। पारिजातवाटिकायां हेमन्तऋतुनाथाय नमः। कदम्भवनवाटिकायां शिशिरऋतुनाथाय नमः। कदम्भवनवाटिकामध्ये श्यामाम्बादेव्यै नमः। पुष्परागरत्नं प्राकारे मृत्युञ्जयनाथाय नमः। पद्मरागरत्नं प्राकारे मातृकाम्बिकायै नमः। ॐ गोमेदकरत्नप्राकारे कालसुन्दरषण्डम्बादेव्यै नमः। वज्ररत्नप्राकारे गन्धर्वपतये विश्वासनाथाय नमः। वज्ररत्नप्राकारे ॐ गन्धर्वपतये विश्वासनाथाय नमः। वैडूर्यरत्नप्राकारे गन्धर्वपतये विश्वासनाथाय नमः। मुक्तावणि ॐ हारिण्मणिरत्नप्राकारे वेदमातरे गायत्र्यम्बादेव्यै नमः। मुक्तावणिरत्नप्राकारे पूर्वदिग्भागे देवेन्द्रनाथाय नमः। मुक्तावणिरत्नप्राकारे आग्नेयदिग्भागे अग्निनाथाय नमः। मुक्तावणिरत्नप्राकारे दक्षिणदिग्भागे यमनाथाय नमः। मुक्तावणिरत्नप्राकारे नैऋत्यदिग्भागे यदुनाथाद्रवामुक्तावनत्रप्राकारे विश्वदिग्भागे वरुणनाथाद्रवामुक्तावनत्रप्राकारे ॐ वायुव्यदिग्भागे समीरनाथाद्रवामुक्तावनत्रप्राकारे उत्तरदिग्भागे कुबेरनाथाद्रवः मुक्तावनत्रप्राकारे ईशानदिग्भागे शतकोटिरुद्रनाथाद्रवः मरगतरत्नप्राकारे ईशानदिग्भागे शतकोटिरुद्रनाथाद्रवः विक्रमरत्नप्राकारे ब्रह्मनाथाद्रवः माणिक्यमणिमण्डपे विष्णुनाथाद्रवः नानारत्नसहस्रस्तम्भमण्डपे शङ्कुनाथाद्रवः अमृतवाटिकाजां ताराम्भादेव्यीर्वः आनन्दवाटिकाजां गुरुकुल्लादेव्यीर्वायुवर्षवाटिकाजां गुरुकुल्लादेव्यीर्वः बालातपोद्गारे मार्ताण्डभैरवाद्रवः चन्द्रिकोद्गारे सोमनाथाद्रवः महाशृङ्गारवटिकाजां रघुपतिनाथाद्रवः चिन्तामणिगृहराजान्तरे महापद्मालव्यमन्नपूर्णादेव्यीर्वः चिन्तामणिगृहराजपूर्वद्वारे दुर्गाभट्टारिकाजिवा चिन्तामणिगृहराज दक्षिणद्वारे वाग्वादिनिम्बाजीवा चिन्तामणिगृहराज विश्वद्वारे त्रिपुरसिद्धान्तसमयनाथायवा चिन्तामणिगृहराज उत्तरद्वारे सम्पत्करी भट्टारिका जीवः चिन्तामणिगृहराजाभ्यन्तरे कुमारकामेश्वरनाथाजिवा पञ्चब्रह्मभावञ्चपुरकाजी श्रीबालाम्बिका जीवः चिन्तामणिगृहराज पूर्वद्वारवाके अमृतेश्वरी अम्बिका जीवा चिन्तामणिगृहराज पूर्वद्वारवाके अमृतेश्वरी अम्बिका जीवः चिन्तामणिगृहराज पूर्वद्वारे श्यामलाम्बाजीवः चिन्तामणिगृहराज पूर्वद्वार उत्तरस्थमनिवेद्य मातङ्ग्यम्बा जीवा चिन्तामणिगृहराज पूर्वद्वार दक्षिणस्थमनिवेद्य वाराह्यम्बा जीवा ललिता चक्रमहारतशृङ्गे ब्रह्मविष्णुरुद्रेश्वरे परमशिवयुक्तसब्दारणा बिन्दुपीठस्थिति कामेश्वरी कामेश्वराम्ब्या नमः ललिता महात्रिपुन्दरि पराभट्टारिका नीलमोडवः श्रीललिता महात्रिपुन्दरि पराभट्टारिकां ध्यायेत्। ॐ वन्दे सिन्दूरारुणविग्रहां तृणजनां माणिक्यमौलिस्फुरति ताराराजकशेखरां स्मितमुखीमाभीनवक्षोरुहां पाणिभ्यामणिपूर्णरत्नषडकं रक्तोद्भरं बिभ्रतीं सौम्यां रत्नगडस्थरक्तचरणां ध्यायेत् पराम्बिकाम् अरुणां गरुडातरङ्गिताक्षीं दतवासाङ्कुशपुष्पबाणचापाम् अडिवादिविरावृतामुजूकैरामित्येव विभावये भवानीं ध्यायेत् पद्मासनस्तां विकसितवदनां पद्मभद्राजदाक्षीं हेमावां पीतवस्त्रां करकलितरसत्तेमपद्मां पराङ्गीं सर्वालङ्कारयुक्तां सततमभजतां भक्तनम्रां भवानीं श्रीविद्यां शान्तमूर्तिं सकलसुरलतां सर्वसम्पत्प्रदात्रीं सकुङ्कुमविलेपरामलिकसुम्बिकस्तूरिकां समन्तहसितेक्षणां सजलजापपासाङ्कुशाम् अशेषजनमोषिणीवर्णमाल्यभूषां परां जपाकुसुमवासुरां जगविदो स्मरेतम्बिकां श्रीललितामहात्रिपुन्दरी अमृतचैतन्यमूर्तिं कल्पयामि नमः। ॐ जातवेतसेतु नवाम सोमोराधि यतोनतः तिवेतः शनं परिषदे दुर्गान् विश्वा नावेव सन्तं दुरिदात्यग्निः। ॐ महापत्वानान्दस्ते कारणानन्दविग्रहे सर्वभूतहिते मातः येह्येहि परमेश्वरि येह्येहि देवदेवेशि त्रिपुरदेवपूजिते परामृतप्रिये शीघ्रं सान्निध्यं कुरु सिद्धिते देवेशि भक्तसुलभे सर्वाभरणसंयुते यावत्त्वां कुशलिष्यामि तावत्त्वं सुस्थिरा भव। बिन्दुपीठगतनिरसेण ब्रह्मात्मकश्रीमन्तामेश्वराङ्गे श्रीविद्याललिता महात्रिपुन्दरी भुवनेश्वरी राजराजेश्वरी पराभट्टारिकां ध्यायामि आवाहयामि। अस्य श्री प्राणप्रतिष्ठा महामन्त्रस्य ब्रह्म विष्णुमहेश्वरार्यः ऋग्यजुस्सामनिर्वाणसन्तां श्रीसकलजगत्सृष्टिस्थितिसंहारकारिणि प्राणशक्तिपरा देवतां बीजमुरीं युक्तिः क्रों कीलकं प्राणप्रतिष्ठार्थे जपेविनियोगः अङ्गुष्ठाभ्यां ह्रीं तर्जनीभ्यां क्रों मध्यमाभ्यां वामनाभिकाभ्यां ह्रीं करटिकाभ्यां नमः क्रों करतलकरुष्टाभ्यां नमः आमृतयाय नमः ह्रीं शिरसे स्वाहा क्रों शिखाजीविषडे आं कवचाय हुं ह्रीं नेत्रत्रयाय वषडे क्रोमस्त्राजपट्पूर्भुवस्रोमदिपन्तः ध्यानं रक्ताम्बोधस्तबोधोल्लसदरुणसरोजातिरूटाकराब्जैः वासं गोदण्डवृक्षोद्भवमणिगुणं किङ्कुशं पञ्चबाणान् विभ्राणाश्रितबालादुन्नसिताभिनवृक्षोरुहाढ्या देवी बालार्धवर्णा भवतु सुखकरि प्राणशक्तिपरा नः। आं ह्रीं क्रों क्रों ह्रीं आं यरलवशससहं हंसः सोऽहं सोऽहं हंसः आं यां रां लां वं सं शं सं हं लं क्षम्। अस्मिन् महामेरुगन्धरे सौभाग्यललिता महात्रिपुन्दरी प्राणाय प्राणाः मूर्तौ जः स्थितः सर्वेन्द्रियाणि वाङ्मनः तत्चक्षुः जिह्वाघ्राण। वाक्पाणिपादपादुपस्थानि प्राणो भानुं जानो दानसमानः यैवागत्य स्वस्ति सुखं निरन्तरं स्वाहा सान्निध्यं कुरु कुरु स्वाहा। आवाहितो भव स्थापितो भव सन्निहितो भव सन्निरुद्धो भव सम्मुखी भव अवकुण्ठिता भव सुप्रीता भव सुप्रसन्ना भव वरदा भव देवी प्रसीद प्रसीदा देवी प्रसीद प्रसीद। बन्धन धेनु योनि पुष्पनमस्कारं मुद्रां तस्य ओं प्राणामदृष्टापजामि भुवः प्राणामदृष्टापजामि शुभः प्राणामदृष्टापजामि भूर्भुवः प्राणामदृष्टाभजामि जीवनदृष्टाभजामि प्राणप्रतिष्ठापकाले प्राणशक्तिः नमः। अमृते अमृतो भवे अमृते श्री अमृतवर्षिणि अमृतं प्राशय प्राशय स्वाहा। सौभाग्यललिता महासुन्दरी परावृतारिका प्राणशक्तिः नमः। अमृतोपहारं कदलीफलताम्बूलं निवेदयामि। अनन्तरमाचमनीयं समर्पयामि। ॐ यो माहाग्ने भागिनकं सन्तवता भागं चिकीर्षति अभागमग्नेदं गुरुवामग्ने भागिनं गुरु। ऐं कायै ईलक्रीं क्लीं सकहरक्रीं सौः सकरक्रीं ऐं ह्रीं श्रीं सौभाग्यललिता महात्रिपुरसुन्दरी परावृतारिकायै नमः। पुनरावाहयामि। आसनार्थमक्षतान् समर्पयामि। पादारविन्दजोपाद्यं समर्पयामि। हस्तजोहार्घ्यं समर्पयामि। आचमनीयं समर्पयामि। मधुपर्कं समर्पयामि। भूर्भुवः स्वः शुद्धोदकस्नानं समर्पयामि। स्नानानन्तरमाचमनीयं समर्पयामि। वस्त्रयज्ञोद उत्तरीय आवरणार्थे अक्षतान् समर्पयामि। दिव्यपरिमलगन्धान् गन्धस्य अलङ्करणार्थं हरिद्रा कुङ्कुमं समर्पयामि। मङ्गलाक्षतान् समर्पयामि। पुष्पमालां समर्पयामि। पुष्पैः सम्पूजयामि। ॐ आब्रह्माण्डविपीलिकान्तदलवृत्सुजृम्भवाणास्फुटं जाग्रत्स्वप्नसुषुप्तिवासगतजा सर्वत्र जातिं यति सा देवी जगदम्बिका भगवती श्रीराजराजेश्वरी श्रीविद्याकरुणानिधिशुभकरी पूजां सदा श्रेयसे। आनन्दवानन्दकरं प्रसन्नं ज्ञानस्वरूपं निजबोधरूपं योगीन्द्रमेढ्यं भवरोगवैद्यं श्रीमद्गुरुं नित्यमहं भजामि। ॐ अधिवदरजापहस्तामपरिमितामोदभारसौभाग्याम् अरुणामतिश्रीकरुणाम् अभिनवगुरुसुन्दरीं वन्दे। ॐ ऐं काये ईलक्रीं क्लीं सकहरक्रीं सौः सकरक्रीं ऐं ह्रीं श्रीं ककाररूपायै नमः। ॐ ऐं काये ईलक्रीं क्लीं सकहरक्रीं सौः सकरक्रीं ऐं ह्रीं श्रीं कल्याणी नमः। ऐं काये ईलक्रीं क्लीं सकहरक्रीं सौः सकरक्रीं ऐं ह्रीं श्रीं कल्याणगुणशालिन्यै नमः। ऐं काये ईलक्रीं क्लीं सकहरक्रीं सौः सकरक्रीं ऐं ह्रीं श्रीं कल्याणशैललजायै नमः। ऐं काये ईलक्रीं क्लीं सकहरक्रीं सौः सकरक्रीं ऐं ह्रीं श्रीं कमनीयायै नमः। ऐं काये ईलक्रीं क्लीं सकहरक्रीं सौः सकरक्रीं ऐं ह्रीं श्रीं ॐ करावध्यै नमः। ऐं काये ईलक्रीं क्लीं सकहरक्रीं सौः सकरक्रीं ऐं ह्रीं श्रीं कमलाक्षी नमः। ऐं काये ईलक्रीं क्लीं सकहरक्रीं सौः सकरक्रीं ऐं ह्रीं श्रीं कल्मषक्ती नमः। ऐं काये ईलक्रीं क्लीं सकहरक्रीं सौः सकरक्रीं ऐं ह्रीं श्रीं करुणामृतसागरायै नमः। ऐं काये ईलक्रीं क्लीं सकहरक्रीं सौः सकरक्रीं ऐं ह्रीं श्रीं कदम्बकारणावासायै नमः। ऐं काये ईलक्रीं क्लीं सकहरक्रीं सौः सकरक्रीं ऐं ह्रीं श्रीं कदम्बकुसुमप्रियायै नमः। ऐं काये ईलक्रीं क्लीं सकहरक्रीं सौः सकरक्रीं ऐं ह्रीं श्रीं गन्धर्वविद्यायै नमः। ऐं काये ईलक्रीं क्लीं सकहरक्रीं सौः सकरक्रीं ऐं ह्रीं श्रीं गन्धर्वजनकाभाङ्गवीक्षणायै नमः। ऐं काये ईलक्रीं क्लीं सकहरक्रीं सौः सकरक्रीं ऐं ह्रीं श्रीं कर्पूरवीडिसौरभ्यकल्लोलगुप्तडायै नमः। ऐं काये ईलक्रीं क्लीं सकहरक्रीं सौः सकरक्रीं ऐं ह्रीं श्रीं कलिदोषहरायै नमः। ऐं काये ईलक्रीं क्लीं सकहरक्रीं सौः सकरक्रीं ऐं ह्रीं श्रीं कञ्चलोचनायै नमः। ऐं काये ईलक्रीं क्लीं सकहरक्रीं सौः सकरक्रीं ऐं ह्रीं श्रीं कम्रविग्रहायै नमः। ऐं काये ईलक्रीं क्लीं सकहरक्रीं सौः सकरक्रीं ऐं ह्रीं श्रीं कर्मादिसाक्षिण्यै नमः। ऐं काये ईलक्रीं क्लीं सकहरक्रीं सौः सकरक्रीं ऐं ह्रीं श्रीं तारयित्र्यै नमः। ऐं काये ईलक्रीं क्लीं सकहरक्रीं सौः सकरक्रीं ऐं ह्रीं श्रीं कर्मफलप्रदायै नमः। ऐं काये ईलक्रीं क्लीं सकहरक्रीं सौः सकरक्रीं ऐं ह्रीं श्रीं एकाररूपायै नमः। ऐं काये ईलक्रीं क्लीं सकहरक्रीं सौः सकरक्रीं ऐं ह्रीं श्रीं एकाक्षर्यै नमः। ऐं काये ईलक्रीं क्लीं सकहरक्रीं सौः सकरक्रीं ऐं ह्रीं श्रीं एकानेकाक्षराकृत्यै नमः। ऐं काये ईलक्रीं क्लीं सकहरक्रीं सौः सकरक्रीं ऐं ह्रीं श्रीं वेददैत्यनिर्देश्यायै नमः। ऐं काये ईलक्रीं क्लीं सकहरक्रीं सौः सकरक्रीं ऐं ह्रीं श्रीं एकानन्दसिदाकृष्टि नमः। ऐं काजेहि लक्रीं क्लीं सकः लक्रीं सौः सकलक्रीं ऐं ह्रीं श्रीं एवमित्यागमाबोध्यायि नमः। ऐं काजेहि लक्रीं क्लीं सकः लक्रीं सौः सकलक्रीं ऐं ह्रीं श्रीं एकभक्तिमदर्शितायि नमः। ऐं काजेहि लक्रीं क्लीं सकः लक्रीं सौः सकलक्रीं ऐं ह्रीं श्रीं एकाग्रचित्तनिर्ध्यातायि नमः। ऐं काजेहि लक्रीं क्लीं सकः लक्रीं सौः सकलक्रीं ऐं ह्रीं श्रीं एषणारहिता धृतायि नमः। ऐं काजेहि लक्रीं क्लीं सकः लक्रीं सौः सकलक्रीं ऐं ह्रीं श्रीं एला सुगन्धिशिखरायि नमः। ऐं काजेहि लक्रीं क्लीं सकः लक्रीं सौः सकलक्रीं ऐं ह्रीं श्रीं येनगूढविनाशिन्यै नमः। ऐं काजेहि लक्रीं क्लीं सकः लक्रीं सौः सकलक्रीं ऐं ह्रीं श्रीं एकभोगायि नमः। ऐं काजेहि लक्रीं क्लीं सकः लक्रीं सौः सकलक्रीं ऐं ह्रीं श्रीं एकरसायि नमः। ऐं काजेहि लक्रीं क्लीं सकः लक्रीं सौः सकलक्रीं ऐं ह्रीं श्रीं एकैश्वर्यप्रदायिन्यै नमः। ऐं काजेहि लक्रीं क्लीं सकः लक्रीं सौः सकलक्रीं ऐं ह्रीं श्रीं एकादरुद्रसाम्राज्यप्रदायि नमः। ऐं काजेहि लक्रीं क्लीं सकः लक्रीं सौः सकलक्रीं ऐं ह्रीं श्रीं एकान्तपूजितायि नमः। ऐं काजेहि लक्रीं क्लीं सकः लक्रीं सौः सकलक्रीं ऐं ह्रीं श्रीं एतमानप्रभायि नमः। ऐं काजेहि लक्रीं क्लीं सकः लक्रीं सौः सकलक्रीं ऐं ह्रीं श्रीं केचिदनेकजगदीश्वर्यै नमः। ऐं काजेहि लक्रीं क्लीं सकः लक्रीं सौः सकलक्रीं ऐं ह्रीं श्रीं एकवीरादिसंसेव्यायि नमः। ऐं काजेहि लक्रीं क्लीं सकः लक्रीं सौः सकलक्रीं ऐं ह्रीं श्रीं एकप्राभवसारिण्यै नमः। ऐं काजेहि लक्रीं क्लीं सकः लक्रीं सौः सकलक्रीं ऐं ह्रीं श्रीं ईकाररूपायि नमः। ऐं काजेहि लक्रीं क्लीं सकः लक्रीं सौः सकलक्रीं ऐं ह्रीं श्रीं ईशित्तर्यै नमः। ऐं काजेहि लक्रीं क्लीं सकः लक्रीं सौः सकलक्रीं ऐं ह्रीं श्रीं ईप्सितार्थप्रदायिन्यै नमः। ऐं काजेहि लक्रीं क्लीं सकः लक्रीं सौः सकलक्रीं ऐं ह्रीं श्रीं ईतृवृत्तिवृन्देश्यायि नमः। ऐं काजेहि लक्रीं क्लीं सकः लक्रीं सौः सकलक्रीं ऐं ह्रीं श्रीं ईश्वरत्वविधायिन्यै नमः। ऐं काजेहि लक्रीं क्लीं सकः लक्रीं सौः सकलक्रीं ऐं ह्रीं श्रीं ईशानादिब्रह्ममयि नमः। ऐं काजेहि लक्रीं क्लीं सकः लक्रीं सौः सकलक्रीं ऐं ह्रीं श्रीं ईशित्वात्यर्थसिद्धिदायि नमः। ऐं काजेहि लक्रीं क्लीं सकः लक्रीं सौः सकलक्रीं ऐं ह्रीं श्रीं ईक्षितर्यै नमः। ऐं काजेहि लक्रीं क्लीं सकः लक्रीं सौः सकलक्रीं ऐं ह्रीं श्रीं ईक्षणसृष्टान्तकोट्यै नमः। ऐं काजेहि लक्रीं क्लीं सकः लक्रीं सौः सकलक्रीं ऐं ह्रीं श्रीं ईश्वरवल्लभायै नमः। ऐं काजेहि लक्रीं क्लीं सकः लक्रीं सौः सकलक्रीं ऐं ह्रीं श्रीं ईडितायै नमः। ऐं काजेहि लक्रीं क्लीं सकः लक्रीं सौः सकलक्रीं ऐं ह्रीं श्रीं ईश्वरार्धाङ्गशरीरायै नमः। ऐं काजेहि लक्रीं क्लीं सकः लक्रीं सौः सकलक्रीं ऐं ह्रीं श्रीं ईशादिदेवतायै नमः। ऐं काजेहि लक्रीं क्लीं सकः लक्रीं सौः सकलक्रीं ऐं ह्रीं श्रीं ईश्वरप्रेरणकर्यै नमः। ऐं काजेहि लक्रीं क्लीं सकः लक्रीं सौः सकलक्रीं ऐं ह्रीं श्रीं ईशताण्डवसाक्षिण्यै नमः। ऐं काजेहि लक्रीं क्लीं सकः लक्रीं सौः सकलक्रीं ऐं ह्रीं श्रीं ईश्वरोत्सङ्करणजायै नमः। ऐं काजेहि लक्रीं क्लीं सकः लक्रीं सौः सकलक्रीं ऐं ह्रीं श्रीं ईदिबाधाविनाशिन्यै नमः। ऐं काजेहि लक्रीं क्लीं सकः लक्रीं सौः सकलक्रीं ऐं ह्रीं श्रीं ईहाविरहितायै नमः। ऐं काजेहि लक्रीं क्लीं सकः लक्रीं सौः सकलक्रीं ऐं ह्रीं श्रीं ईशक्त्यै नमः। ऐं काजेहि लक्रीं क्लीं सकः लक्रीं सौः सकलक्रीं ऐं ह्रीं श्रीं ईशस्विधारणायै नमः। ऐं काजेहि लक्रीं क्लीं सकः लक्रीं सौः सकलक्रीं ऐं ह्रीं श्रीं लकाररूपायै नमः। ऐं काजेहि लक्रीं क्लीं सकः लक्रीं सौः सकलक्रीं ऐं ह्रीं श्रीं ललितायै नमः। ऐं काजेहि लक्रीं क्लीं सकः लक्रीं सौः सकलक्रीं ऐं ह्रीं श्रीं लक्ष्मीवाणीनिषेवितायै नमः। ऐं काजेहि लक्रीं क्लीं सकः लक्रीं सौः सकलक्रीं ऐं ह्रीं श्रीं लागिन्यै नमः। ऐं काजेहि लक्रीं क्लीं सकः लक्रीं सौः सकलक्रीं ऐं ह्रीं श्रीं ललनारूपायै नमः। ऐं काजेहि लक्रीं क्लीं सकः लक्रीं सौः सकलक्रीं ऐं ह्रीं श्रीं लसत्ताडिमपाडलायै नमः। ऐं काजेहि लक्रीं क्लीं सकः लक्रीं सौः सकलक्रीं ऐं ह्रीं श्रीं ललन्तिकालसद्बालायै नमः। ऐं काजेहि लक्रीं क्लीं सकः लक्रीं सौः सकलक्रीं ऐं ह्रीं श्रीं ललाटनगरार्चितायै नमः। ऐं काजेहि लक्रीं क्लीं सकः लक्रीं सौः सकलक्रीं ऐं ह्रीं श्रीं लक्षणोज्ज्वलदिव्याङ्क्यै नमः। ऐं काजेहि लक्रीं क्लीं सकः लक्रीं सौः सकलक्रीं ऐं ह्रीं श्रीं लक्षकोट्यण्डराजिकायै नमः। ऐं काजेहि लक्रीं क्लीं सकः लक्रीं सौः सकलक्रीं ऐं ह्रीं श्रीं। लक्ष्यात्तायै नमः। ऐं कायै लक्रीं क्लीं सकः लक्रीं सौः सकः लक्रीं ऐं ह्रीं श्रीं रक्षणागन्ध्यायै नमः। ऐं कायै लक्रीं क्लीं सकः लक्रीं सौः सकः लक्रीं ऐं ह्रीं श्रीं लब्धकामायै नमः। ऐं कायै लक्रीं क्लीं सकः लक्रीं सौः सकः लक्रीं ऐं ह्रीं श्रीं लताधनभैरवः। ऐं कायै लक्रीं क्लीं सकः लक्रीं सौः सकः लक्रीं ऐं ह्रीं श्रीं ललामराजललिकायै नमः। ऐं कायै लक्रीं क्लीं सकः लक्रीं सौः सकः लक्रीं ऐं ह्रीं श्रीं लम्भिमुक्तालदाञ्चितायै नमः। ऐं कायै लक्रीं क्लीं सकः लक्रीं सौः सकः लक्रीं ऐं ह्रीं श्रीं लम्बोदरप्रसवे नमः। ऐं कायै लक्रीं क्लीं सकः लक्रीं सौः सकः लक्रीं ऐं ह्रीं श्रीं लभ्यायै नमः। ऐं कायै लक्रीं क्लीं सकः लक्रीं सौः सकः लक्रीं ऐं ह्रीं श्रीं लभ्यायै नमः। ऐं कायै लक्रीं क्लीं सकः लक्रीं सौः सकः लक्रीं ऐं ह्रीं श्रीं लज्जाढ्यायै नमः। ऐं कायै लक्रीं क्लीं सकः लक्रीं सौः सकः लक्रीं ऐं ह्रीं श्रीं लयवर्जितायै नमः। ऐं कायै लक्रीं क्लीं सकः लक्रीं सौः सकः लक्रीं ऐं ह्रीं श्रीं ह्रीङ्काररूपायै नमः। ऐं कायै लक्रीं क्लीं सकः लक्रीं सौः सकः लक्रीं ऐं ह्रीं श्रीं ह्रीङ्कारणगजायै नमः। ऐं कायै लक्रीं क्लीं सकः लक्रीं सौः सकः लक्रीं ऐं ह्रीं श्रीं ह्रीं पदप्रियायै नमः। ऐं कायै लक्रीं क्लीं सकः लक्रीं सौः सकः लक्रीं ऐं ह्रीं श्रीं ह्रीङ्कारबीजायै नमः। ऐं कायै लक्रीं क्लीं सकः लक्रीं सौः सकः लक्रीं ऐं ह्रीं श्रीं ह्रीङ्कारमन्त्रायै नमः। ऐं कायै लक्रीं क्लीं सकः लक्रीं सौः सकः लक्रीं ऐं ह्रीं श्रीं ह्रीङ्कारलक्षणायै नमः। ऐं कायै लक्रीं क्लीं सकः लक्रीं सौः सकः लक्रीं ऐं ह्रीं श्रीं ह्रीङ्कारजपसुप्रीतायै नमः। ऐं कायै लक्रीं क्लीं सकः लक्रीं सौः सकः लक्रीं ऐं ह्रीं श्रीं ह्रीं मध्ये नमः। ऐं कायै लक्रीं क्लीं सकः लक्रीं सौः सकः लक्रीं ऐं ह्रीं श्रीं ह्रीं विभूषणायै नमः। ऐं कायै लक्रीं क्लीं सकः लक्रीं सौः सकः लक्रीं ऐं ह्रीं श्रीं ह्रीं शीलायै नमः। ऐं कायै लक्रीं क्लीं सकः लक्रीं सौः सकः लक्रीं ऐं ह्रीं श्रीं ह्रीं पदाराध्यायै नमः। ऐं कायै लक्रीं क्लीं सकः लक्रीं सौः सकः लक्रीं ऐं ह्रीं श्रीं ह्रीं गर्भायै नमः। ऐं कायै लक्रीं क्लीं सकः लक्रीं सौः सकः लक्रीं ऐं ह्रीं श्रीं ह्रीं प्रतापितायै नमः। ऐं कायै लक्रीं क्लीं सकः लक्रीं सौः सकः लक्रीं ऐं ह्रीं श्रीं ह्रीङ्कारवाच्यायै नमः। ऐं कायै लक्रीं क्लीं सकः लक्रीं सौः सकः लक्रीं ऐं ह्रीं श्रीं ह्रीङ्कारपूज्यायै नमः। ऐं कायै लक्रीं क्लीं सकः लक्रीं सौः सकः लक्रीं ऐं ह्रीं श्रीं ह्रीङ्कारपीठिकायै नमः। ऐं कायै लक्रीं क्लीं सकः लक्रीं सौः सकः लक्रीं ऐं ह्रीं श्रीं ह्रीङ्कारवेद्यायै नमः। ऐं कायै लक्रीं क्लीं सकः लक्रीं सौः सकः लक्रीं ऐं ह्रीं श्रीं ह्रीङ्कारचिन्त्यायै नमः। ऐं कायै लक्रीं क्लीं सकः लक्रीं सौः सकः लक्रीं ऐं ह्रीं श्रीं ह्रीं नमः। ऐं कायै लक्रीं क्लीं सकः लक्रीं सौः सकः लक्रीं ऐं ह्रीं श्रीं ह्रीं शरीरिण्यै नमः। ऐं कायै लक्रीं क्लीं सकः लक्रीं सौः सकः लक्रीं ऐं ह्रीं श्रीं अकाररूपायै नमः। ऐं कायै लक्रीं क्लीं सकः लक्रीं सौः सकः लक्रीं ऐं ह्रीं श्रीं हरदर्पूजितायै नमः। ऐं कायै लक्रीं क्लीं सकः लक्रीं सौः सकः लक्रीं ऐं ह्रीं श्रीं हरिणेक्षणायै नमः। ऐं कायै लक्रीं क्लीं सकः लक्रीं सौः सकः लक्रीं ऐं ह्रीं श्रीं हरप्रियायै नमः। ऐं कायै लक्रीं क्लीं सकः लक्रीं सौः सकः लक्रीं ऐं ह्रीं श्रीं हराराध्यायै नमः। ऐं कायै लक्रीं क्लीं सकः लक्रीं सौः सकः लक्रीं ऐं ह्रीं श्रीं हरिब्रह्मेन्द्रवन्दितायै नमः। ऐं कायै लक्रीं क्लीं सकः लक्रीं सौः सकः लक्रीं ऐं ह्रीं श्रीं अजारूढासेविताङ्कर्यै नमः। ऐं कायै लक्रीं क्लीं सकः लक्रीं सौः सकः लक्रीं ऐं ह्रीं श्रीं अजारूढासेविताङ्कर्यै नमः। ऐं कायै लक्रीं क्लीं सकः लक्रीं सौः सकः लक्रीं ऐं ह्रीं श्रीं अयमेधसमर्चितायै नमः। ऐं कायै लक्रीं क्लीं सकः लक्रीं सौः सकः लक्रीं ऐं ह्रीं श्रीं हर्यक्षवाहनायै नमः। ऐं कायै लक्रीं क्लीं सकः लक्रीं सौः सकः लक्रीं ऐं ह्रीं श्रीं हर्यक्षवाहनायै नमः। ऐं कायै लक्रीं क्लीं सकः लक्रीं सौः सकः लक्रीं ऐं ह्रीं श्रीं हंसवाहनायै नमः। ऐं कायै लक्रीं क्लीं सकः लक्रीं सौः सकः लक्रीं ऐं ह्रीं श्रीं हतधानवायै नमः। ऐं कायै लक्रीं क्लीं सकः लक्रीं सौः सकः लक्रीं ऐं ह्रीं श्रीं हत्यादिपावसमन्यै नमः। ऐं कायै लक्रीं क्लीं सकः लक्रीं सौः सकः लक्रीं ऐं ह्रीं श्रीं हरिदस्वादिसेवितायै नमः। ऐं कायै लक्रीं क्लीं सकः लक्रीं सौः सकः लक्रीं ऐं ह्रीं श्रीं अस्थिकुम्भोर्भुङ्गकुशायै नमः। ऐं कायै लक्रीं क्लीं सकः लक्रीं सौः सकः लक्रीं ऐं ह्रीं श्रीं अस्थिकृतिप्रियाङ्करायै नमः। ऐं काली लक्रीं क्लीं सकः लक्रीं सौः सकलक्रीं ऐं ह्रीं श्रीं हरिद्रा कुङ्कुमादिक्काली नमः। ऐं काली लक्रीं क्लीं सकः लक्रीं सौः सकलक्रीं ऐं ह्रीं श्रीं हरिजस्वात्यपराचिदाजी नमः। ऐं काली लक्रीं क्लीं सकः लक्रीं सौः सकलक्रीं ऐं ह्रीं श्रीं हरिहे सखी नमः। ऐं काली लक्रीं क्लीं सकः लक्रीं सौः सकलक्रीं ऐं ह्रीं श्रीं हादिविद्याजी नमः। ऐं काली लक्रीं क्लीं सकः लक्रीं सौः सकलक्रीं ऐं ह्रीं श्रीं हालामधारसाजी नमः। ऐं काली लक्रीं क्लीं सकः लक्रीं सौः सकलक्रीं ऐं ह्रीं श्रीं सकाररूपाजी नमः। ऐं काली लक्रीं क्लीं सकः लक्रीं सौः सकलक्रीं ऐं ह्रीं श्रीं सर्वज्ञाजी नमः। ऐं काली लक्रीं क्लीं सकः लक्रीं सौः सकलक्रीं ऐं ह्रीं श्रीं सर्वेशी नमः। ऐं काली लक्रीं क्लीं सकः लक्रीं सौः सकलक्रीं ऐं ह्रीं श्रीं सर्वमङ्गलाजी नमः। ऐं काली लक्रीं क्लीं सकः लक्रीं सौः सकलक्रीं ऐं ह्रीं श्रीं सर्वकर्तरजी नमः। ऐं काली लक्रीं क्लीं सकः लक्रीं सौः सकलक्रीं ऐं ह्रीं श्रीं सर्वभर्तरजी नमः। ऐं काली लक्रीं क्लीं सकः लक्रीं सौः सकलक्रीं ऐं ह्रीं श्रीं सर्वहन्तरजी नमः। ऐं काली लक्रीं क्लीं सकः लक्रीं सौः सकलक्रीं ऐं ह्रीं श्रीं सनातनाजी नमः। ऐं काली लक्रीं क्लीं सकः लक्रीं सौः सकलक्रीं ऐं ह्रीं श्रीं सर्वानुवध्याजी नमः। ऐं काली लक्रीं क्लीं सकः लक्रीं सौः सकलक्रीं ऐं ह्रीं श्रीं सर्वाङ्गसुन्दरजी नमः। ऐं काली लक्रीं क्लीं सकः लक्रीं सौः सकलक्रीं ऐं ह्रीं श्रीं सर्वसाक्षिण्यै नमः। ऐं काली लक्रीं क्लीं सकः लक्रीं सौः सकलक्रीं ऐं ह्रीं श्रीं सर्वात्मिकाजी नमः। ऐं काली लक्रीं क्लीं सकः लक्रीं सौः सकलक्रीं ऐं ह्रीं श्रीं सर्वसौख्यदातरजी नमः। ऐं काली लक्रीं क्लीं सकः लक्रीं सौः सकलक्रीं ऐं ह्रीं श्रीं सर्वविमोचिन्यै नमः। ऐं काली लक्रीं क्लीं सकः लक्रीं सौः सकलक्रीं ऐं ह्रीं श्रीं सर्वाधाराजी नमः। ऐं काली लक्रीं क्लीं सकः लक्रीं सौः सकलक्रीं ऐं ह्रीं श्रीं सर्वगदाजी नमः। ऐं काली लक्रीं क्लीं सकः लक्रीं सौः सकलक्रीं ऐं ह्रीं श्रीं सर्वाभूणवर्जिताजी नमः। ऐं काली लक्रीं क्लीं सकः लक्रीं सौः सकलक्रीं ऐं ह्रीं श्रीं ॐ सर्वारुणाजी नमः। ऐं काली लक्रीं क्लीं सकः लक्रीं सौः सकलक्रीं ऐं ह्रीं श्रीं सर्वमात्रे नमः। ऐं काली लक्रीं क्लीं सकः लक्रीं सौः सकलक्रीं ऐं ह्रीं श्रीं सर्वभूषणभूषिताजी नमः। ऐं काली लक्रीं क्लीं सकः लक्रीं सौः सकलक्रीं ऐं ह्रीं श्रीं गगारार्ताजी नमः। ऐं काली लक्रीं क्लीं सकः लक्रीं सौः सकलक्रीं ऐं ह्रीं श्रीं कालहन्तरजी नमः। ऐं काली लक्रीं क्लीं सकः लक्रीं सौः सकलक्रीं ऐं ह्रीं श्रीं कामेश्ची नमः। ऐं काली लक्रीं क्लीं सकः लक्रीं सौः सकलक्रीं ऐं ह्रीं श्रीं कामसञ्जीवन्जी नमः। ऐं काली लक्रीं क्लीं सकः लक्रीं सौः सकलक्रीं ऐं ह्रीं श्रीं कल्याजी नमः। ऐं काली लक्रीं क्लीं सकः लक्रीं सौः सकलक्रीं ऐं ह्रीं श्रीं कठिनस्तरमण्डलाजी नमः। ऐं काली लक्रीं क्लीं सकः लक्रीं सौः सकलक्रीं ऐं ह्रीं श्रीं करघोरवे नमः। ऐं काली लक्रीं क्लीं सकः लक्रीं सौः सकलक्रीं ऐं ह्रीं श्रीं कलानाथमुक्ती नमः। ऐं काली लक्रीं क्लीं सकः लक्रीं सौः सकलक्रीं ऐं ह्रीं श्रीं रसजिताम्बुदाजी नमः। ऐं काली लक्रीं क्लीं सकः लक्रीं सौः सकलक्रीं ऐं ह्रीं श्रीं कटाक्षस्यन्तिकरुणाजी नमः। ऐं काली लक्रीं क्लीं सकः लक्रीं सौः सकलक्रीं ऐं ह्रीं श्रीं कपाली प्राणनाजिकाजी नमः। ऐं काली लक्रीं क्लीं सकः लक्रीं सौः सकलक्रीं ऐं ह्रीं श्रीं कारुण्यविग्रहाजी नमः। ऐं काली लक्रीं क्लीं सकः लक्रीं सौः सकलक्रीं ऐं ह्रीं श्रीं कान्ताजी नमः। ऐं काली लक्रीं क्लीं सकः लक्रीं सौः सकलक्रीं ऐं ह्रीं श्रीं गान्धिदूतजपामुखी नमः। ऐं काली लक्रीं क्लीं सकः लक्रीं सौः सकलक्रीं ऐं ह्रीं श्रीं कलालाभाजी नमः। ऐं काली लक्रीं क्लीं सकः लक्रीं सौः सकलक्रीं ऐं ह्रीं श्रीं कम्बुकण्ठी नमः। ऐं काली लक्रीं क्लीं सकः लक्रीं सौः सकलक्रीं ऐं ह्रीं श्रीं ॐ करणर्जितपल्लवाजी नमः। ऐं काली लक्रीं क्लीं सकः लक्रीं सौः सकलक्रीं ऐं ह्रीं श्रीं कल्पवल्लीसमुजाजी नमः। ऐं काली लक्रीं क्लीं सकः लक्रीं सौः सकलक्रीं ऐं ह्रीं श्रीं कस्तूरतिलकाञ्चिताजी नमः। ऐं काली लक्रीं क्लीं सकः लक्रीं सौः सकलक्रीं ऐं ह्रीं श्रीं हकारार्ताजी नमः। ऐं काली लक्रीं क्लीं सकः लक्रीं सौः सकलक्रीं ऐं ह्रीं श्रीं हंसगद्धी नमः। ऐं काली लक्रीं क्लीं सकः लक्रीं सौः सकलक्रीं ऐं ह्रीं श्रीं हाटकावरणोज्ज्वलाजी नमः। ऐं काली लक्रीं क्लीं सकः लक्रीं सौः सकलक्रीं। क्रीं ऐं श्रीं श्रीं हारहारकुशाभोगायै नमः। ऐं कायै लक्रीं क्लीं सकः लक्रीं सौः सकलक्रीं ऐं ह्रीं श्रीं हाकिन्यै नमः। ऐं कायै लक्रीं क्लीं सकः लक्रीं सौः सकलक्रीं ऐं ह्रीं श्रीं मल्यवर्जितायै नमः। ऐं कायै लक्रीं क्लीं सकः लक्रीं सौः सकलक्रीं ऐं ह्रीं श्रीं हरिद्वरिसमाराध्यायै नमः। ऐं कायै लक्रीं क्लीं सकः लक्रीं सौः सकलक्रीं ऐं ह्रीं श्रीं हठात्कारहदासुरायै नमः। ऐं कायै लक्रीं क्लीं सकः लक्रीं सौः सकलक्रीं ऐं ह्रीं श्रीं हर्षप्रदायै नमः। ऐं कायै लक्रीं क्लीं सकः लक्रीं सौः सकलक्रीं ऐं ह्रीं श्रीं हविर्भोक्तर्यै नमः। ऐं कायै लक्रीं क्लीं सकः लक्रीं सौः सकलक्रीं ऐं ह्रीं श्रीं आर्तसन्तपसावहायै नमः। ऐं कायै लक्रीं क्लीं सकः लक्रीं सौः सकलक्रीं ऐं ह्रीं श्रीं हल्लीहालास्य सन्तुष्टायै नमः। ऐं कायै लक्रीं क्लीं सकः लक्रीं सौः सकलक्रीं ऐं ह्रीं श्रीं हंसमन्त्रार्थरूपिण्यै नमः। ऐं कायै लक्रीं क्लीं सकः लक्रीं सौः सकलक्रीं ऐं ह्रीं श्रीं हारणोपादाननिर्मुक्तायै नमः। ऐं कायै लक्रीं क्लीं सकः लक्रीं सौः सकलक्रीं ऐं ह्रीं श्रीं हर्षिण्यै नमः। ऐं कायै लक्रीं क्लीं सकः लक्रीं सौः सकलक्रीं ऐं ह्रीं श्रीं हरिसोदर्यै नमः। ऐं कायै लक्रीं क्लीं सकः लक्रीं सौः सकलक्रीं ऐं ह्रीं श्रीं हा हा हू हू मुखस्तुत्यायै नमः। ऐं कायै लक्रीं क्लीं सकः लक्रीं सौः सकलक्रीं ऐं ह्रीं श्रीं हा निवर्तिवर्जितायै नमः। ऐं कायै लक्रीं क्लीं सकः लक्रीं सौः सकलक्रीं ऐं ह्रीं श्रीं ऐं कविनहृदयायै नमः। ऐं कायै लक्रीं क्लीं सकः लक्रीं सौः सकलक्रीं ऐं ह्रीं श्रीं हरिगोपारुणांशुकायै नमः। ऐं कायै लक्रीं क्लीं सकः लक्रीं सौः सकलक्रीं ऐं ह्रीं श्रीं लकाराख्यायै नमः। ऐं कायै लक्रीं क्लीं सकः लक्रीं सौः सकलक्रीं ऐं ह्रीं श्रीं लतापूज्यायै नमः। ऐं कायै लक्रीं क्लीं सकः लक्रीं सौः सकलक्रीं ऐं ह्रीं श्रीं लयस्त्रीउद्भवेश्वर्यै नमः। ऐं कायै लक्रीं क्लीं सकः लक्रीं सौः सकलक्रीं ऐं ह्रीं श्रीं लास्यदर्शनसन्तुष्टायै नमः। ऐं कायै लक्रीं क्लीं सकः लक्रीं सौः सकलक्रीं ऐं ह्रीं श्रीं ॐ लाभालाभविवर्जितायै नमः। ऐं कायै लक्रीं क्लीं सकः लक्रीं सौः सकलक्रीं ऐं ह्रीं श्रीं लङ्केधराज्ञायै नमः। ऐं कायै लक्रीं क्लीं सकः लक्रीं सौः सकलक्रीं ऐं ह्रीं श्रीं लावण्यसारिण्यै नमः। ऐं कायै लक्रीं क्लीं सकः लक्रीं सौः सकलक्रीं ऐं ह्रीं श्रीं लावण्यसारिण्यै नमः। ऐं कायै लक्रीं क्लीं सकः लक्रीं सौः सकलक्रीं ऐं ह्रीं श्रीं लघुसिद्धिदायै नमः। ऐं कायै लक्रीं क्लीं सकः लक्रीं सौः सकलक्रीं ऐं ह्रीं श्रीं लाक्षारसवर्णाभायै नमः। ऐं कायै लक्रीं क्लीं सकः लक्रीं सौः सकलक्रीं ऐं ह्रीं श्रीं लक्ष्मणाग्रजपूजितायै नमः। ऐं कायै लक्रीं क्लीं सकः लक्रीं सौः सकलक्रीं ऐं ह्रीं श्रीं लभ्येतरायै नमः। ऐं कायै लक्रीं क्लीं सकः लक्रीं सौः सकलक्रीं ऐं ह्रीं श्रीं लब्धभुक्तिसुलभायै नमः। ऐं कायै लक्रीं क्लीं सकः लक्रीं सौः सकलक्रीं ऐं ह्रीं श्रीं मम लाङ्करायुधायै नमः। ऐं कायै लक्रीं क्लीं सकः लक्रीं सौः सकलक्रीं ऐं ह्रीं श्रीं लग्नचामरहस्तश्री शारदापरिपीडितायै नमः। ऐं कायै लक्रीं क्लीं सकः लक्रीं सौः सकलक्रीं ऐं ह्रीं श्रीं लज्जावतसमाराध्यायै नमः। ऐं कायै लक्रीं क्लीं सकः लक्रीं सौः सकलक्रीं ऐं ह्रीं श्रीं लम्पटायै नमः। ऐं कायै लक्रीं क्लीं सकः लक्रीं सौः सकलक्रीं ऐं ह्रीं श्रीं लघुलेश्वन्यै नमः। ऐं कायै लक्रीं क्लीं सकः लक्रीं सौः सकलक्रीं ऐं ह्रीं श्रीं लब्धमानायै नमः। ऐं कायै लक्रीं क्लीं सकः लक्रीं सौः सकलक्रीं ऐं ह्रीं श्रीं लब्धरसायै नमः। ऐं कायै लक्रीं क्लीं सकः लक्रीं सौः सकलक्रीं ऐं ह्रीं श्रीं लब्धसम्पत्सम्बन्धी नमः। ऐं कायै लक्रीं क्लीं सकः लक्रीं सौः सकलक्रीं ऐं ह्रीं श्रीं ह्रीं नमः। ऐं कायै लक्रीं क्लीं सकः लक्रीं सौः सकलक्रीं ऐं ह्रीं श्रीं ह्रीङ्काराध्यायै नमः। ऐं कायै लक्रीं क्लीं सकः लक्रीं सौः सकलक्रीं ऐं ह्रीं श्रीं ह्रीं नमः। ऐं कायै लक्रीं क्लीं सकः लक्रीं सौः सकलक्रीं ऐं ह्रीं श्रीं ह्रीं श्रावण्यै नमः। ऐं कायै लक्रीं क्लीं सकः लक्रीं सौः सकलक्रीं ऐं ह्रीं श्रीं ह्रीङ्कारकुण्ठाग्निशिखायै नमः। ऐं कायै लक्रीं क्लीं सकः लक्रीं सौः सकलक्रीं ऐं ह्रीं श्रीं ॐ ह्रीङ्कारसरिचन्द्रिकायै नमः। ऐं कायै लक्रीं क्लीं सकः लक्रीं सौः सकलक्रीं ऐं ह्रीं श्रीं ह्रीङ्कारभास्करवृक्षी नमः। ऐं कायै लक्रीं क्लीं सकः लक्रीं सौः सकलक्रीं ऐं ह्रीं श्रीं ऐं कारां बोधचञ्चलायै नमः। ऐं काजेति लक्रीं क्लीं सगः लक्रीं सौः सगलक्रीं ऐं ह्रीं श्रीं ह्रीं कारगन्धाङ्गुरिकायै नमः। ऐं काजेति लक्रीं क्लीं सगः लक्रीं सौः सगलक्रीं ॐ ऐं ह्रीं श्रीं ॐ ह्रीं कारतरागणायै नमः। ऐं काजेति लक्रीं क्लीं सगः लक्रीं सौः सगलक्रीं ऐं ह्रीं श्रीं ह्रीं कारदीर्घिका हंसी नमः। ऐं काजेति लक्रीं क्लीं सगः लक्रीं सौः सगलक्रीं ऐं ह्रीं श्रीं ह्रीं कारोध्यानकेटन्यै नमः। ऐं काजेति लक्रीं क्लीं सगः लक्रीं सौः सगलक्रीं ऐं ह्रीं श्रीं ह्रीं कारारण्यहरण्यै नमः। ऐं काजेति लक्रीं क्लीं सगः लक्रीं सौः सगलक्रीं ऐं ह्रीं श्रीं ह्रीं कारावालवल्लभ्यै नमः। ऐं काजेति लक्रीं क्लीं सगः लक्रीं सौः सगलक्रीं ऐं ह्रीं श्रीं ह्रीं कारपञ्चरशक्त्यै नमः। ऐं काजेति लक्रीं क्लीं सगः लक्रीं सौः सगलक्रीं ऐं ह्रीं श्रीं ह्रीं काराङ्कटदीपिकायै नमः। ऐं काजेति लक्रीं क्लीं सगः लक्रीं सौः सगलक्रीं ऐं ह्रीं श्रीं ह्रीं कारगन्धरासुण्ढी नमः। ऐं काजेति लक्रीं क्लीं सगः लक्रीं सौः सगलक्रीं ऐं ह्रीं श्रीं ह्रीं काराम्भोजभृङ्गिकायै नमः। ऐं काजेति लक्रीं क्लीं सगः लक्रीं सौः सगलक्रीं ऐं ह्रीं श्रीं ह्रीं कादर्वणोमाध्यै नमः। ऐं काजेति लक्रीं क्लीं सगः लक्रीं सौः सगलक्रीं ऐं ह्रीं श्रीं ह्रीं कारदर्वञ्चर्यै नमः। ऐं काजेति लक्रीं क्लीं सगः लक्रीं सौः सगलक्रीं ऐं ह्रीं श्रीं सकाराख्यायै नमः। ऐं काजेति लक्रीं क्लीं सगः लक्रीं सौः सगलक्रीं ऐं ह्रीं श्रीं समरसायै नमः। ऐं काजेति लक्रीं क्लीं सगः लक्रीं सौः सगलक्रीं ऐं ह्रीं श्रीं सकलागम संस्तुतायै नमः। ऐं काजेति लक्रीं क्लीं सगः लक्रीं सौः सगलक्रीं ऐं ह्रीं श्रीं सर्ववेदान्ततात्पर्यभूम्यै नमः। ऐं काजेति लक्रीं क्लीं सगः लक्रीं सौः सगलक्रीं ऐं ह्रीं श्रीं सदसदाश्रयायै नमः। ऐं काजेति लक्रीं क्लीं सगः लक्रीं सौः सगलक्रीं ऐं ह्रीं श्रीं सकलायै नमः। ऐं काजेति लक्रीं क्लीं सगः लक्रीं सौः सगलक्रीं ऐं ह्रीं श्रीं सच्चिदानन्दायै नमः। ऐं काजेति लक्रीं क्लीं सगः लक्रीं सौः सगलक्रीं ऐं ह्रीं श्रीं साध्यायै नमः। ऐं काजेति लक्रीं क्लीं सगः लक्रीं सौः सगलक्रीं ऐं ह्रीं श्रीं सद्गतिदायिन्यै नमः। ऐं काजेति लक्रीं क्लीं सगः लक्रीं सौः सगलक्रीं ऐं ह्रीं श्रीं सनकादिमुनिध्येयायै नमः। ऐं काजेति लक्रीं क्लीं सगः लक्रीं सौः सगलक्रीं ऐं ह्रीं श्रीं सदाशिवकुटुम्बिन्यै नमः। ऐं काजेति लक्रीं क्लीं सगः लक्रीं सौः सगलक्रीं ऐं ह्रीं श्रीं सकलाधिष्ठानरूपायै नमः। ऐं काजेति लक्रीं क्लीं सगः लक्रीं सौः सगलक्रीं ऐं ह्रीं श्रीं सत्यरूपायै नमः। ऐं काजेति लक्रीं क्लीं सगः लक्रीं सौः सगलक्रीं ऐं ह्रीं श्रीं समाकृत्यै नमः। ऐं काजेति लक्रीं क्लीं सगः लक्रीं सौः सगलक्रीं ऐं ह्रीं श्रीं सर्वप्रपञ्चनिर्मातर्यै नमः। ऐं काजेति लक्रीं क्लीं सगः लक्रीं सौः सगलक्रीं ऐं ह्रीं श्रीं समानादिकवर्जितायै नमः। ऐं काजेति लक्रीं क्लीं सगः लक्रीं सौः सगलक्रीं ऐं ह्रीं श्रीं ॐ सर्वोत्तुङ्गायै नमः। ऐं काजेति लक्रीं क्लीं सगः लक्रीं सौः सगलक्रीं ऐं ह्रीं श्रीं सङ्गहीनायै नमः। ऐं काजेति लक्रीं क्लीं सगः लक्रीं सौः सगलक्रीं ऐं ह्रीं श्रीं सगुणायै नमः। ऐं काजेति लक्रीं क्लीं सगः लक्रीं सौः सगलक्रीं ऐं ह्रीं श्रीं सकलेष्टदायै नमः। ऐं काजेति लक्रीं क्लीं सगः लक्रीं सौः सगलक्रीं ऐं ह्रीं श्रीं कगारण्यै नमः। ऐं काजेति लक्रीं क्लीं सगः लक्रीं सौः सगलक्रीं ऐं ह्रीं श्रीं ॐ काव्यरोरायै नमः। ऐं काजेति लक्रीं क्लीं सगः लक्रीं सौः सगलक्रीं ऐं ह्रीं श्रीं कामेश्वरमनोहरायै नमः। ऐं काजेति लक्रीं क्लीं सगः लक्रीं सौः सगलक्रीं ऐं ह्रीं श्रीं कामेश्वरप्राणनाट्यै नमः। ऐं काजेति लक्रीं क्लीं सगः लक्रीं सौः सगलक्रीं ऐं ह्रीं श्रीं कामेशोत्सङ्गवासिन्यै नमः। ऐं काजेति लक्रीं क्लीं सगः लक्रीं सौः सगलक्रीं ऐं ह्रीं श्रीं कामेश्वर आलिङ्गिताङ्क्यै नमः। ऐं काजेति लक्रीं क्लीं सगः लक्रीं सौः सगलक्रीं ऐं ह्रीं श्रीं कामेश्वरसुखप्रदायै नमः। ऐं काजेति लक्रीं क्लीं सगः लक्रीं सौः सगलक्रीं ऐं ह्रीं श्रीं कामेश्वरप्रणगिन्यै नमः। ऐं काजेति लक्रीं क्लीं सगः लक्रीं सौः सगलक्रीं ऐं ह्रीं श्रीं कामेश्वरविलासिन्यै नमः। ऐं काजेति लक्रीं क्लीं सगः लक्रीं सौः सगलक्रीं ऐं ह्रीं श्रीं कामेश्वरतपस्सिद्ध्यै नमः। ऐं काजेति लक्रीं क्लीं सगः लक्रीं सौः सगलक्रीं ऐं ह्रीं श्रीं कामेश्वरवनप्रियायै नमः। ऐं काजेति लक्रीं क्लीं सगः लक्रीं सौः सगलक्रीं ऐं ह्रीं श्रीं कामेश्वरप्राणनादायै नमः। ऐं काजेति लक्रीं क्लीं सगः लक्रीं सौः सगलक्रीं। कामेश्वर ब्रह्मविद्यायै नमः। ऐं कायै लक्रीं क्लीं सकः लक्रीं सौः सकलक्रीं मां ऐं ह्रीं श्रीं कामेश्वर गृहेश्वरी नमः। ऐं कायै लक्रीं क्लीं सकः लक्रीं सौः सकलक्रीं ऐं ह्रीं श्रीं कामेश्वर आह्लादगत्यै नमः। ऐं कायै लक्रीं क्लीं सकः लक्रीं सौः सकलक्रीं ऐं ह्रीं श्रीं कामेश्वर महेश्वरी नमः। ऐं कायै लक्रीं क्लीं सकः लक्रीं सौः सकलक्रीं ऐं ह्रीं श्रीं कामेश्वरी नमः। ऐं कायै लक्रीं क्लीं सकः लक्रीं सौः सकलक्रीं ऐं ह्रीं श्रीं कामकोटिनरजायै नमः। ऐं कायै लक्रीं क्लीं सकः लक्रीं सौः सकलक्रीं ऐं ह्रीं श्रीं काङ्क्षितार्थदायै नमः। ऐं कायै लक्रीं क्लीं सकः लक्रीं सौः सकलक्रीं ऐं ह्रीं श्रीं लकारण्यै नमः। ऐं कायै लक्रीं क्लीं सकः लक्रीं सौः सकलक्रीं ऐं ह्रीं श्रीं लब्धरूपायै नमः। ऐं कायै लक्रीं क्लीं सकः लक्रीं सौः सकलक्रीं ऐं ह्रीं श्रीं लब्धजये नमः। ऐं कायै लक्रीं क्लीं सकः लक्रीं सौः सकलक्रीं ऐं ह्रीं श्रीं लब्धवाञ्छितायै नमः। ऐं कायै लक्रीं क्लीं सकः लक्रीं सौः सकलक्रीं ऐं ह्रीं श्रीं लब्धभावमनोधूरायै नमः। ऐं कायै लक्रीं क्लीं सकः लक्रीं सौः सकलक्रीं ऐं ह्रीं श्रीं लब्धाहङ्कारदुर्गमायै नमः। ऐं कायै लक्रीं क्लीं सकः लक्रीं सौः सकलक्रीं ऐं ह्रीं श्रीं लब्धशक्ति नमः। ऐं कायै लक्रीं क्लीं सकः लक्रीं सौः सकलक्रीं ऐं ह्रीं श्रीं लब्धदेहायै नमः। ऐं कायै लक्रीं क्लीं सकः लक्रीं सौः सकलक्रीं ऐं ह्रीं श्रीं लब्धैश्वरिकसमुन्नत्यै नमः। ऐं कायै लक्रीं क्लीं सकः लक्रीं सौः सकलक्रीं ऐं ह्रीं श्रीं ॐ लब्धैश्वरिकसमुन्नत्यै नमः। ऐं कायै लक्रीं क्लीं सकः लक्रीं सौः सकलक्रीं ऐं ह्रीं श्रीं लब्धवृद्ध्यै नमः। ऐं कायै लक्रीं क्लीं सकः लक्रीं सौः सकलक्रीं ऐं ह्रीं श्रीं लब्धलीलायै नमः। ऐं कायै लक्रीं क्लीं सकः लक्रीं सौः सकलक्रीं ऐं ह्रीं श्रीं लब्धलीलायै नमः। ऐं कायै लक्रीं क्लीं सकः लक्रीं सौः सकलक्रीं ऐं ह्रीं श्रीं लब्धयौवनचारिण्यै नमः। ऐं कायै लक्रीं क्लीं सकः लक्रीं सौः सकलक्रीं ऐं ह्रीं श्रीं लब्धादिर्वाङ्गसौन्दर्यायै नमः। ऐं कायै लक्रीं क्लीं सकः लक्रीं सौः सकलक्रीं ऐं ह्रीं श्रीं ॐ लब्धविभ्रमायै नमः। ऐं कायै लक्रीं क्लीं सकः लक्रीं सौः सकलक्रीं ऐं ह्रीं श्रीं लब्धरागायै नमः। ऐं कायै लक्रीं क्लीं सकः लक्रीं सौः सकलक्रीं ऐं ह्रीं श्रीं लब्धवृद्ध्यै नमः। ऐं कायै लक्रीं क्लीं सकः लक्रीं सौः सकलक्रीं ऐं ह्रीं श्रीं लब्धनानागमसिद्ध्यै नमः। ऐं कायै लक्रीं क्लीं सकः लक्रीं सौः सकलक्रीं ऐं ह्रीं श्रीं लब्धभोगायै नमः। ऐं कायै लक्रीं क्लीं सकः लक्रीं सौः सकलक्रीं ऐं ह्रीं श्रीं लब्धसुखायै नमः। ऐं कायै लक्रीं क्लीं सकः लक्रीं सौः सकलक्रीं ऐं ह्रीं श्रीं लब्धहर्षाभिपूजितायै नमः। ऐं कायै लक्रीं क्लीं सकः लक्रीं सौः सकलक्रीं ऐं ह्रीं श्रीं ह्रीङ्कारमूर्त्यै नमः। ऐं कायै लक्रीं क्लीं सकः लक्रीं सौः सकलक्रीं ऐं ह्रीं श्रीं ॐ ह्रीङ्कारसौदशृङ्गभौतिकायै नमः। ऐं कायै लक्रीं क्लीं सकः लक्रीं सौः सकलक्रीं ऐं ह्रीं श्रीं ह्रीङ्कारदुग्धाब्धिजुदायै नमः। ऐं कायै लक्रीं क्लीं सकः लक्रीं सौः सकलक्रीं ऐं ह्रीं श्रीं ह्रीङ्कारकमलेन्द्रायै नमः। ऐं कायै लक्रीं क्लीं सकः लक्रीं सौः सकलक्रीं ऐं ह्रीं श्रीं ह्रीङ्कारमणिदीपार्चिषे नमः। ऐं कायै लक्रीं क्लीं सकः लक्रीं सौः सकलक्रीं ऐं ह्रीं श्रीं ह्रीङ्कारदरुचारिकायै नमः। ऐं कायै लक्रीं क्लीं सकः लक्रीं सौः सकलक्रीं ऐं ह्रीं श्रीं ह्रीङ्कारवेडकमण्ड्यै नमः। ऐं कायै लक्रीं क्लीं सकः लक्रीं सौः सकलक्रीं ऐं ह्रीं श्रीं ह्रीङ्कारादर्शबिम्बिदायै नमः। ऐं कायै लक्रीं क्लीं सकः लक्रीं सौः सकलक्रीं ऐं ह्रीं श्रीं ह्रीङ्कारघोषाशिलतायै नमः। ऐं कायै लक्रीं क्लीं सकः लक्रीं सौः सकलक्रीं ऐं ह्रीं श्रीं ह्रीङ्कारासारणतक्यै नमः। ऐं कायै लक्रीं क्लीं सकः लक्रीं सौः सकलक्रीं ऐं ह्रीं श्रीं ह्रीङ्कारशुक्तिकामुखामण्यै नमः। ऐं कायै लक्रीं क्लीं सकः लक्रीं सौः सकलक्रीं ऐं ह्रीं श्रीं ह्रीङ्कारबोधितायै नमः। ऐं कायै लक्रीं क्लीं सकः लक्रीं सौः सकलक्रीं ऐं ह्रीं श्रीं ह्रीङ्कारमयसौवर्णस्तम्भविद्रुमपुत्रिकायै नमः। ऐं कायै लक्रीं क्लीं सकः लक्रीं सौः सकलक्रीं ऐं ह्रीं श्रीं ह्रीङ्कारवेदोमृडते नमः। ऐं कायै लक्रीं क्लीं सकः लक्रीं सौः सकलक्रीं ऐं ह्रीं श्रीं ह्रीङ्कारद्वरदक्षिणायै नमः। ऐं कायै लक्रीं क्लीं सकः लक्रीं सौः सकलक्रीं ऐं ह्रीं श्रीं ह्रीङ्कारनन्दनारावणवकल्पकवल्लर्यै नमः। ऐं काये लक्रीं क्लीं सगः लक्रीं सौः सग लक्रीं ऐं ह्रीं श्रीं ह्रीं कालकिमोद्गन्धायै नमः। ऐं काये लक्रीं क्लीं सगः लक्रीं सौः सग लक्रीं ऐं ह्रीं श्रीं ह्रीं कालार्णवस्तुभायै नमः। ऐं काये लक्रीं क्लीं सगः लक्रीं सौः सग लक्रीं ऐं ह्रीं श्रीं ह्रीं कालमन्त्रसर्वस्वायै नमः। ऐं काये लक्रीं क्लीं सगः लक्रीं सौः सग लक्रीं ऐं ह्रीं श्रीं ह्रीं कारपरसौख्यदायै नमः। ॐ आ ब्रह्माण्डविवेदिकां तदनुभृत्सुविजृम्भमाणा स्फुटं जाग्रत्स्वप्नसुषुप्तिभासगतया सर्वत्र जातिं यति सा देवी जगदम्बिका भगवती श्रीराजराजेश्वरी श्रीविद्याकरुणानिधिः शुभकरी पूजात् सदा श्रेयसे सौभाग्यललिता महात्रिपुन्दरी भट्टारिकायै नमो नमः। नानाविधपरिमलपत्रपुष्पाणि त्रिशति नामार्चनं सम्पूर्णं धूपदीपनैवेद्यादिनाराध्य। ॐ पुष्पं देताजोहोत्सनाभं प्रतिष्ठितां वेधावृत्त्येव तिष्ठति राजाधिराजादिप्रसङ्गिनाधिने नमो वयं वीः श्रवणाय कुर्महे समे कामां कामकामाय मह्यं कामेश्वरो वीः श्रवणो ददातु कुबेराय वैश्रवणाय महाराजाय नमः। अग्निमेळे पुरोहितं विघ्नस्याधेयं मृत्युजं होतारमृत्नधातैवं निषेध्वोर्जयत्वा वाजपस्तो भाजपस्तदेवोपस्तपिता प्रार्पयति श्रेष्ठतमाजकर्मणे अग्नाजाहि वेदजे गृणारोहं यथातगे निहोदासत्सि बर्हिषि सन्नो देवीरविष्टजापो भवन्तु वीतजे एषियोरविश्रवन्तु नः। अदादोदर्शपूर्णवासो या आख्यास्यावः साधिमुख्यहोत्रमुहद्वान्यवावीजं वृणीयाग्नेर्वात्तदादीरगस्योन्नमुख्यं पटयति आद्यं पुरुषमीशानं गुरुभूतं पुरस्कृतं परमेकाक्षरं ब्रह्मा व्यक्ताव्यक्तः सनाधारम्। स्वस्ति प्रजाभ्य परिपालयन्तां न्यायेन मार्गेण महिं महीषाः गोगोसुरेभ्य समस्तनित्यं लोकाः समस्ताः सुखिनो भवन्तु। काले वर्षतवर्जन्यः पृथिवी सस्यचारिणि देशोऽयं शोभरहिता सज्जना सन्तर्भजा स्वस्ति मन्त्रार्था सत्या सबला सन्ति भवन्तो महान्तो गृह्णन्तु। अस्य देवदेव्याः महादेव्याः श्रीमदखिलाण्डकोटिब्रह्माण्डराजत्यायाः जगज्जनन्याः जगद्रक्षणदीक्षितायाः भक्तानां सकलघट्टनष्टायां निवृत्तिप्रदायकायाः भक्तानां सकलसुखसौभाग्यप्रदायिन्यायाः दिव्यमङ्गलविग्रहायाः श्रीमते सौभाग्यललिता महात्रिपुरसुन्दरी पराभट्टारिका परिपूर्णप्रसादद्वारा ललिता नवरात्रिपुण्यकाल पञ्चविधि साकेन्द्रनिवृत्तिजवान श्री सौभाग्यललिता श्रीरामार्चनमध्ये सम्भावित मन्त्रतन्त्रक्रियावृत्तिशुद्धाकालनियमलोपादिकं सत्यपि तत्सर्वं यथोक्तं यदा शास्त्रानुष्ठितं भगवती प्रीतिकरं सर्वे भक्तजनक्षेमकरं च पूजादि भवन्तो महान्तो अनुगृह्णन्तु। सर्वेषां भक्तमहाजनानां सहकुटुम्बानाम् इष्टापूर्तिः सुधावाप्तिः षडात्रिनिवृत्तिश्च पूजादि भवन्तो महान्तो अनुगृह्णन्तु। लोकाः समस्ताः सुखिनो भवन्तु। समस्तसन्मङ्गलानि सन्तु। अयं सर्वः उत्तरोत्तराभिवृद्धिरस्तु। सर्वं श्री सपरिवार श्रीविद्या ललिता महात्रिपुरसुन्दरी पराभट्टारिका दिव्यपादनलिलार्पितं भवतु। तथैवास्तु। ॐ भूर्भुवस्सुतः महाबलेन प्रतिदं सर्वं त्रैलोक्यं चराचरं परस्यास्य प्रदानेन सफलास्तमनोरथाः सौभाग्यललिता महात्रिपुरसुन्दरी पराभट्टारिका नमो नमः। Please take the Panchamukha Karpura Arati. गुह्यादिगुह्यगोत्रीत्वं गृहाणास्त्वं भूचरं सिद्धिर्भवतु मे देवी त्वत्प्रसादान् मयि स्थिरा अनेन दिव्यमङ्गलपूजनेन भगवती सर्वात्मिका सौभाग्यललिता महात्रिपुरसुन्दरी पराभट्टारिका प्रीयतां जगदम्बार्पणमस्तु। ॐ लवन्देह पुत्रान् लवन्देह पौत्रान् सर्वस्याभ्यै सर्वस्यैत्यै सर्वमेव तेनाहाप्नोति सर्वं जयति। हृद्यास्महं जीर्णमसोपसद्यामित्रं देवं मित्रतेजन्नोस्तनूर्हातान् हविषा वर्तयन्तः सदञ्जीवं जरदस्य वीराः धान्यं धनं वसुम्भः पुत्रलाभं शतसंवत्सरं दीर्घमायुः दीर्घायुष्यमस्तु। सौभाग्यललिता महात्रिपुरसुन्दरी पराभट्टारिका प्रसादबलसिद्धिरस्तु। Please take the Saubhagya Lalita Trisati Puja Prasada. Please take the Prasada. So we successfully completed the Vasanta Navaratri 2026 special day 5. Saubhagya Lalitha Saraswati Puja. We specially thanks our registered devotees who participated in this event and made more auspicious. Thanks for choosing us, thanks for watching, thanks for your participation.